भाग्य चांगलं असेल त्याला आमच्या नामाचा छंद लागेल आणि त्याच्या मुखात सतत नाम जप असेल आणि आमच्या नामाची गोडी निर्माण होईल. ध्यानी मनी स्वप्नी ही नाम संजीवनी वदनी असेल, त्याला निरंतर सुखाची प्राप्ती होईल. जसं मधाचं सेवन करण्यासाठी भ्रमर कमळ फुलात गुंतून पडतो आणि अत्यंत आनंदाने आणि आदराने मधाचा आस्वाद घेतो, आमच्या भक्ताचे मन आमच्या नामाचे ध्यान लागून उच्च पातळीवर स्थिर होते. मन नामात एकाग्र होईल, त्याची चंचलता नाहीशी होईल आणि त्याचे उन्मन होईल. अरे नामस्मरण हेच प्रपंच व परम. स्वागत आहे स्वामी भक्तांनो. आज आपण एक अनोखी दिव्य आणि भक्तिपूर्ण यात्रा सुरू करत आहोत, श्री स्वामी समर्थांच्या अद्भुत मंत्राच्या रूपामध्ये. आज तुम्ही ऐकणार आहात श्री स्वामी समर्थांचा असा एक मंत्र, ज्या मंत्राने असंख्य भक्तांचे जीवन बदलून टाकले आहे. हा मंत्र केवळ शब्दांचा उच्चार नाही, तर तो आहे स्वामींच्या कृपेचा स्पर्श, एक असा अनुभव जो तुम्हाला थेट स्वामी समर्थांच्या दिव्य शक्तीशी जोडून टाकतो. हा मंत्र ज्यांनी ज्यांनी भक्तिपूर्वक ऐकला त्यांना त्यांच्या आयुष्यात अपूर्व आनंद, मनशांती आणि आश्चर्यचकित करणाऱ्या आनंददायक बातम्या मिळाल्या आहेत. होय, अनेक भक्तांनी अनुभवले आहे की हा मंत्र ऐकताना त्यांना आनंदाची एखादी बातमी मिळाली आहे. हे क्षण अत्यंत पवित्र आहेत. आपले डोळे मिटा, मन शांत करा आणि अंतःकरण उघडा, कारण स्वामी समर्थ महाराजांचा आशीर्वाद ह्या मंत्रातून तुमच्यापर्यंत पोहोचणार आहे. हा मंत्र सामान्य मंत्र नाही, यामध्ये आहेत अशा दिव्य तत्वांची शक्ती जी मन, शरीर आणि आत्मा यांना शुद्ध करून टाकतात. तुम्ही आरोग्य, सुख, शांती, यश किंवा एखाद्या चमत्काराची अपेक्षा करत असाल तर हा मंत्र ती शक्ती तुमच्यापर्यंत पोहोचवू शकते. हा केवळ एक व्हिडिओ नाही, ही आहे एक भक्तिमार्गाची वाट, एक अशी संधी जिच्यामार्फत तुम्ही स्वतःला स्वामी समर्थांच्या चरणी समर्पित करू शकता. संपूर्ण मंत्र नक्की ऐका, मध्येच थांबवू नका, व्हिडिओ स्किप करू नका, कारण या मंत्राच्या वेळीच कदाचित एखादा संदेश, एखादी खून किंवा एखादी आनंदाची बातमी तुमच्यापर्यंत पोहोचू शकते. अनेक भक्तांनी हा मंत्र दररोज ऐकल्यामुळे आपल्या जीवनात परिवर्तन झाल्याचे अनुभवले आहे. आता तुमची वेळ आहे, म्हणूनच हा व्हिडिओ तुमच्या समोर आला आहे. तर चला सुरू करूया ही दिव्य आणि भक्तिपूर्ण यात्रा संपूर्ण विश्वासाने, संपूर्ण समर्पणाने आणि श्री स्वामी समर्थांच्या कृपेशी एकरूप होण्याच्या भावनेने मनपूर्वक, आणि जाणून घ्या की स्वामी समर्थ महाराज तुमच्या अंतःकरणाशी काय बोलत आहेत. जय जय श्री स्वामी समर्थ. श्री स्वामी समर्थ नमो नमः. आरोग्यधननिर्मिताय नमः. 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 श्री स्वामी समर्थ नमो नमः। आरोग्यधननिर्मिताय नमः। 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 श्री स्वामी समर्थ।